इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झाः आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राष्ट्र परिष्कारान् अभिलक्ष्य सबलं प्रत्यपादयत् यत् संयुक्त राष्ट्रस्य भूमिका प्रासंगिकतयोः समीक्षणार्थम् एतस्य भद्रतर भविष्य स्वरूप निर्धारणार्थं च अयम् उपयुक्तो हि कालः। रक्षामन्त्री प्रावोचत् यत् भारतीय सैन्यबलानि देशस्य स्वाभिमान रक्षार्थं पूर्णतया सन्नद्धानि सन्ति। देशे कोविड 19 संक्रमणात् मुक्तिमाप्तवतां जनानां प्रतिशतता समेध्य 63.33% संवृत्तास्ति। अपि च आकाशवाण्याः संस्कृत साप्ताहिकी इति साप्ताहिक्याः श्रव्य संस्कृत वार्ता पत्रिकायाः तृतीयांकस्य प्रसारणम् अधुनैव किञ्चित् कालानन्तरम्। वार्ताः विशदीकृत्य संयुक्त राष्ट्रस्य आर्थिक सामाजिक परिषदः उच्चस्तरीयं सत्रं दृश्य श्रव्य संवाद तन्त्र माध्यमेन सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राष्ट्र परिष्कारान् अभिलक्ष्य सबलं प्रत्यपादयत् यत् संयुक्त राष्ट्रस्य भूमिका प्रासंगिकतयोः समीक्षणार्थम् एतस्य भद्रतर भविष्य स्वरूप निर्धारणार्थं च अयम् उपयुक्तो हि कालः वर्तते। श्रीमोदी अवादीत् यत् द्वितीय विश्व युद्ध समाप्तेः पश्चात् संयुक्त राष्ट्रस्य संघटनानन्तरम् अधुनावधि नैकविध परिवर्तनानि जातानि, अस्मात् अपेक्षाः अपि समेधिताः। ध्यानास्पदमस्ति यत् विगते मासे संयुक्त राष्ट्र सुरक्षा परिषदः अस्थायि सदस्यत्वेन भारतस्य चयनानन्तरं प्रधानमन्त्रिणा न्यूयॉर्कस्थस्य संयुक्त राष्ट्रियार्थिक सामाजिक परिषदः एतद्वर्षीयम् उच्चस्तरीय सत्रं सम्बोधितम्। उपवेशनमिदं प्रतिवर्षम् आयोज्यते यत्र प्रशासनानि, शासकीयेतर क्षेत्राणि, नागरिकाः, शिक्षाविदः, उच्चस्तरीय प्रतिनिधयः, नैके चान्ये अधिकारिणः सहभागित्वम् आवहन्ति। एतद्वर्षीय सत्रस्य विषयोऽस्ति कोविड 19 महामार्याः अनन्तरं बहुपक्षवादः, 75 वर्षपूर्त्यवसरे कीदृशस्य संयुक्त राष्ट्रस्य आवश्यकता विद्यते इति। रक्षामन्त्रिणा राजनाथ सिंहेन गतवासरे पूर्वीय लद्दाखस्य सीमवर्ति क्षेत्राणां यात्रा समनुष्ठिता। भारत चीनयोः सद्यस्तन सीमा विवादारम्भानन्तरं रक्षामन्त्रिणः अस्य क्षेत्रस्य इयं प्रथमा यात्रा वर्तते। पैंगोंग सो सरोवर तीरे श्री सिंहः सैनिकान् सम्बोधितवान्। असौ प्रावोचत् यत् भारतीय सैन्यबलानि देशस्य स्वाभिमान रक्षार्थं पूर्णतया सन्नद्धानि सन्ति। तेनोक्तं यत् भारतेन सर्वदा विश्व शान्ति सन्देशः प्रसारितः। अस्माकं कृते सकलमपि विश्वं कुटुम्बमिव वर्तते, परञ्च वयं स्वाभिमानाघातं न कथमपि सहिष्यामहे। देशे कोविड 19 संक्रमणात् मुक्तिमाप्तवतां जनानां प्रतिशतता समेध्य 63.33% संवृत्तास्ति। अधुनावधि आहत्य 57,75,000+ 35,000+ कोरोना रोगिणः स्वस्थीभूताः। विगते अहोरात्रे नूतनाभिलेखानुसारि 42,90,022,000 संक्रमिताः स्वस्थाः संवृत्ताः। प्रिय श्रोतारः, आकाशवाण्याः संस्कृत साप्ताहिकी इति साप्ताहिक्याः श्रव्य संस्कृत वार्ता पत्रिकायाः तृतीयांकस्य प्रसारणम् अद्य प्रातः 10:07 FM वार्ता प्रणालिकाभिर्भविष्यति। कार्यक्रममिमं पुनः रविवासरे 100.1 MHz इत्यत्र श्रोतुं शक्यते। श्रव्य पत्रिकेयं newsonair.com इति अस्मदीये अन्तर्जाल स्थानके आकाशवाण्याः आधिकारिकयोः YouTube Twitter स्थात्रयोश्च उपलब्धा भविष्यति। संस्करणेऽस्मिन् महाराष्ट्रस्य सांगलीस्थाः विद्यालयीय बालाः पंचतंत्र श्रीमद् भगवद्गीता संस्कृत लोककथाधृतं मनोहर वाचिकाभिनयं विधास्यन्ति इति। वार्ताः।